ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवी मुद्राप्रदायकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमोत्रे नमः ॐ रक्षोविध्वंसकारकाय नमः ॐ परविद्यापरिहर्त्रे नमः ॐ परसूर्यविनाशनाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशकाय नमः ॐ भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मिकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कविसेनानायकाय नमः ॐ भविष्यच्चतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ चञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ काराग्रहविमोक्त्रे नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीशूनवे नमः ॐ सीताशोकनिवारणाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाद्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किणीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमादनशैलस्ताय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वर्धिमैनाकपूजिताय नमः ॐ कबलीकृतमार्ताण्डमण्डलाय नमः ॐ मीतेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागभीषाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवननराहर्त्रे नमः ॐ सुते नमः ॐ वाग्मिने नमः ॐ धृतव्रताय नमः
ఓం కాలనేమి ప్రమథనాయ నమః ఓం హరిమర్కట మర్కటాయ నమః ఓం దాంతాయ నమః ఓం శాంతాయ నమః ఓం ప్రసన్నాత్మనే నమః ఓం దశకంఠమదాపహాయ నమః ఓం యోగినే నమః ఓం రామకథాలోలాయ నమః ఓం సీతాన్వేషణ పండితాయ నమః ఓం వజ్రదంశాయ నమః ఓం వజ్రనఖాయ నమః ఓం రుద్రబీజ సముద్భవాయ నమః ఓం ఇంద్రజిత్ ప్రహితామోఘ బ్రహ్మాస్త్ర వినివర్తకాయ నమః ఓం పార్థద్వజాగ్ర సంవాసాయ నమః ఓం శరపంజర హేళకాయ నమః ఓం దశ బాహవే నమః ఓం లోక పూజ్యాయ నమః ఓం జాంబవత్ ప్రీతివర్ధనాయ నమః ఓం సీతా సమేత శ్రీరామ పాద సేవాధురంధరాయ నమః ఓం ఆంజనేయాయ నమః ఓం మహావీరాయ నమః ఓం హనుమతే నమః ఓం మారుతాత్మజాయ నమః